श्रीराम सहस्रनाम स्तोत्रम ध्यानं ध्यायेदाजानुबाहुं धृतशरधनुसंबद्धपद्मासनस्थं पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिलल्लोचनो नीरदाभं नानालङ्कारदीप्तं दधतमुरुजटामण्डलं रामचन्द्रं नीलाम्बोधरकान्तिकान्तमनिशं वीरासनाध्यासिनं मुद्रां ज्ञानमयीं दधानमपरं हस्ताम्बुजं जानुनी सीतां पार्श्वगतां सरोरुहकरां विद्युन्निभां राघवां पश्यन्तीं मुकुटाङ्गदादिविविधा कल्पोज्ज्वलाङ्गं भजे। स्तोत्रं राजीवलोचनः श्रीमान् श्रीरामो रघुपुङ्गवः रामभद्रः सदाचारो राजेन्द्रो जानकीपतिः अग्रगण्यो वरेण्यश्च वरदः परमेश्वरः जनार्दनो जितामित्रः परार्थैकप्रयोजनः विश्वामित्रप्रियो दान्तः शत्रुजिच्छत्रुतापनः सर्वज्ञः सर्वदेवादिः शरण्यो वालिमर्दनः ज्ञानभाव्यपरिच्छेद्यो वाग्मी सत्यव्रतः शुचिः ज्ञानगम्यो दृढप्रज्ञः खरध्वंसी प्रतापवान् द्युतिमानात्मवान् वीरो जितक्रोधो रिमर्दनः विश्वरूपो विशालाक्षः प्रभुः परिदृढो दृढः ईशः खड्गधरः श्रीमान् कौसलेयो नसूयकः विपुलांशो महोरस्कः परमेष्ठी परायणः सत्यव्रतः सत्यसन्धो गुरुः परमधार्मिकः लोकज्ञो लोकवन्द्यश्च लोकात्मा लोककृत्परः अनादिर्भगवान् सेव्यो जितमायो रघुद्वहः रामो दयाकरो दक्षः सर्वज्ञः सर्वपावनः ब्रह्मण्यो नीतिमान् गोप्ता सर्वदेवमयो हरिः सुन्दरः पीतवासाश्च सूत्रकारः पुरातनः सौम्यो महर्षिः कोदण्डी सर्वज्ञः सर्वकोविदः कविः सुग्रीववरदः सर्वपुण्याधिकप्रदः भव्यो जितारि षड्वर्गो महोदरो घनासनः सुकीर्तिरादिपुरुषः कान्तः पुण्यकृतागमः अकल्मषश्चतुर्बाहुः सर्वावासो दुरासदः स्मितभाषी निवृत्तात्मा स्मृतिमान् वीर्यवान् प्रभुः धीरो दान्तो घनश्यामः सर्वायुधविशारदः अध्यात्मयोगनिलयः सुमना लक्ष्मणाग्रजः सर्वतीर्थमयसूरः सर्वयज्ञफलप्रदः यज्ञस्वरूपी यज्ञेशो जरामरणवर्जितः वर्णाश्रमकरो वर्णी शत्रुजित्पुरुषोत्तमः विभीषणप्रतिष्ठाता परमात्मा परात्परः प्रमाणभूतो दुर्गेयः पूर्णः परपुरञ्जयः अनन्तदृष्टिरानन्दो धनुर्वेदो धनुर्धरः गुणाकरो गुणश्रेष्ठः सच्चिदानन्दविग्रहः अभिवन्द्यो महाकायो विश्वकर्मा विशारदः विनीतात्मा वीतरागस्तपस्वी सो जनेश्वरः कल्याणप्रकृतिः कल्पः सर्वेशः सर्वकामदः अक्षयः पुरुषः साक्षी
केशवः पुरुषोत्तमः लोकाध्यक्षो महामायो विभीषणवरप्रदः आनन्दविग्रहो ज्योतिर्हनुमत्प्रभुरव्ययः भ्राजिष्णुः सहनो भोक्ता सत्यवादी बहुश्रुतः सुखदः कारणं कर्ता भवबन्धविमोचनः देवचूडामणिर्नेता ब्रह्मण्यो ब्रह्मवर्धनः संसारोत्तारको रामः सर्वदुःखविमोक्षकृत विद्वत्तमो विश्वकर्ता विश्वहर्ता च विश्वकृत नित्यो नियतकल्याणः सीताशोकविनाशकृत काकुत्स्थः पुण्डरीकाक्षो विश्वामित्रभयापहः मारीचमथनो रामो विराधवधपण्डितः दुःस्वप्ननाशनो रम्यः किरीटी त्रिदशाधिपः महाधनुर्महाकायो भीमो भीमपराक्रमः तत्त्वस्वरूपी तत्त्वज्ञस्तत्त्ववादी सुविक्रमः भूतात्मा भूतकृतस्वामी कालज्ञानी महापटुः अनिर्भिन्नो गुणग्राही निष्कलङ्कः कलङ्कः स्वभावभद्रशत्रुघ्नः केशवः स्थाणुरीश्वरः भूताधिशम्भुरादित्यः स्तविष्ठः शाश्वतो ध्रुवः कवची कुण्डली चक्री खड्गी भक्तजनप्रियः अमृत्युर्जन्मरहितः सर्वजित् सर्वगोचरः अनुत्तमो प्रमेयात्मा सर्वादिगुणसागरः समः समात्मा समगो जटामुकुटमण्डितः अजेयः सर्वभूतात्मा विश्वक्सेनो महातपः लोकाध्यक्षो महाबाहु रमृतो वेदवित्तमः सहिष्णुः सद्गतिः शास्ता विश्वयोनिर्महाद्युतिः अतीन्द्र ऊर्जितः प्रांशु रूपेन्द्रो वामनो बलिः धनुर्वेदो विधाता च ब्रह्मा विष्णुश्च शङ्करः हंसो मरीचिर्गोविन्दो रत्नगर्भो महामतिः व्यासो वाचस्पतिः सर्वदर्पितासुरमर्दनः जानकीवल्लभः पूज्यः प्रकटः प्रीतिवर्धनः सम्भवोत्तीन्द्रियो वेद्यो निर्देशो जाम्बवत्प्रभुः मदनो मथनो व्यापी विश्वरूपो निरञ्जनः नारायणोऽग्रणीः साधुर्जटायु प्रीतिवर्धनः नैकरूपो जगन्नाथः सुरकार्यहितः स्वभूः जितक्रोधो जितारातिः प्लवगाधिपराज्यदः वसुधः सुभुजो नैक मायो भव्य प्रमोदनः चण्डांशुः सिद्धिदः कल्पः शरणागतवत्सलः अगदो रोगहर्ता च मन्त्रज्ञो मन्त्रभावनः सौमित्रिवत्सलो धुर्यो व्यक्ताव्यक्तस्वरूपधृक् वसिष्ठो ग्रामणीः श्रीमान् नुकूलः प्रियंवदः अतुलः सात्विको धीरः सरासनविशारदः ज्येष्ठः सर्वगुणोपेतः शक्तिमास्ताटकान्तकः वैकुण्ठः प्राणिनां प्राणः कमठः कमलापतिः गोवर्धनधरो वत्स्यः रूपः कारुण्यसागरः कुम्भकर्णप्रभेता च गोपीगोपालसंवृतः मायावी व्यापको व्यापी रैणुकेयबलापहः पिनाकमथनो वन्द्यः समर्थो गरुडध्वजः लोकत्रयाश्रयो लोकचरितो भरताग्रजः श्रीधरः सद्गतिर्लोक साक्षी नारायणो बुधः मनोवेगी मनोरूपी पूर्णः पुरुषपुङ्गवः यदुश्रेष्ठो यदुपतिर्भूतावासः सुविक्रमः तेजोधरो धराधारश्चतुर्मूर्तिर्महानिधिः
चाडूरमर्दनो दिव्य शान्तो भरतवन्दितः शब्दातिगो गभीरात्मा कोमलाङ्गः प्रजागरः लोकगर्भशेषसायी क्षीराब्धिनिलयोमलः आत्मयोनिरदीनात्मा सहस्राक्षः सहस्रपात् अमृतांशुर्महागर्भ निवृत्त विषयस्पृहः त्रिकालज्ञो मुनिः साक्षी विहाय सगतिः कृती परजन्यः कुमुदो भूता वासः कमललोचनः श्रीवत्सवक्षाः श्रीवासो वीरः लक्ष्मणाग्रजः लोकाभिरामो लोकारी मर्दनः सेवकप्रियः सनातनतमो मेघ श्यामलो राक्षसान्तकृत दिव्यायुधधरस्त्री मान् प्रमेयो जितेन्द्रियः भूदेववन्द्यो जनक प्रियकृत प्रपितामहः उत्तमः सात्विकः सत्यः सत्यसन्धस्त्रिविक्रमः सुब्रतः सुलभः सूक्ष्मः सुघोषः सुखदः सुधीः दामोदरोच्युतः सारङ्गी वामनो मधुराधिपः देवकीनन्दनः सौरिः सूरः कैटभमर्दनः सप्ततालप्रभेत्ता च मित्रवंशप्रवर्धनः कालस्वरूपी कालात्मा कालः कल्याणदः कविः संवत्सर ऋतुः पक्षो ययनं दिवसो युगः स्तव्यो विविक्तो निर्लेपः सर्वव्यापी निराकुलः अनादिनिधनः सर्वलोकपूज्यो निरामयः रसो रसज्ञः सारज्ञो लोकसारो रसात्मकः सर्वदुःखातिगो विद्या राशिः परमगोचरः शेषो विशेषो विगत कल्मषो रघुनायकः वर्णश्रेष्ठो वर्णवाह्यो वरण्यो वर्ण्यगुणोज्ज्वलः कर्मसाक्ष्यमरश्रेष्ठो देवदेवः सुखप्रदः देवाधिदेवो देवर्षिर्देवासुरनमस्कृतः सर्वदेवमयश्चक्री सारङ्गपाणि रघुत्तमः मनोबुद्धिरहङ्कारः प्रकृतिः पुरुषोऽव्ययः अहल्यापावनः स्वामी पितृभक्तो वरप्रदः न्यायो न्यायी नयी श्रीमान् नयो नगधरो ध्रुवः लक्ष्मीं विश्वम्भरा भरता देवेन्द्रो बलिमर्दनः बाणारिमर्दनो यज्वा नोत्तमो मुनिसेवितः देवाग्रणीः शिवध्यान तत्परः परमः परः सामगेयः प्रियो क्रूरः पुण्यकीर्तिसुलोचनः पुण्यः पुण्याधिकः पूर्वः पूर्णः पूरयिता रविः जटिलः कल्मषध्वान्त प्रभञ्जन विभावसुः अव्यक्तलक्षणो व्यक्तो दशास्य द्विपकेसरी कलानिधिः कलानाथो कमलानन्दवर्धनः जयी जितादिः सर्वादिः समनो भवभञ्जनः अलङ्करिष्णुरचलो रोचिष्णुर्विक्रमोत्तमः आसु शब्दपतिः शब्दा गोचरो रञ्जनो रघुः निशब्दः प्रणवो माली स्थूलः सूक्ष्मो विलक्षणः आत्मयोनिरयोनिश्च सप्तजिह्वः सहस्रपात् सनातनतमस्त्रग्वी पेशलोजविनाम्बरः शक्तिमान् शङ्खभ्रन्नाथः गदापद्मरथाङ्गभृत् निरीहो निर्विकल्पश्च चिद्रूपो वीतसाध्वसः शताननः सहस्राक्षः शतमूर्तिर्घनप्रभः हृतपुण्डरीकशयनः कठिनोद्रव एव च उग्रो ग्रहपतिः श्रीमान् समर्थो नर्थनाशनः अधर्मशत्रुरक्षोघ्नः पुरुहूतः पुरुष्टुतः ब्रह्मगर्भो बृहद्गर्भो
धर्मधेनुर्धनागमः हिरण्यगर्भो ज्योतिषमान् सुललाटः सुविक्रमः शिवपूजारतः श्रीमान् भवानी प्रियकृतद्वसी नरो नारायणः श्यामः कपर्दीनीललोहितः रुद्रः पशुपतिस्थाणुर्विश्वामित्रो द्विजेश्वरः मातामहो मातरिस्वा विरिञ्चो विष्टरस्रवाः अक्षोभ्यः सर्वभूतानां चण्डः सत्यपराक्रमः वालखिल्यो महाकल्पः कल्पवृक्षः कलाधरः निदाघस्तपनो मोघः श्लक्ष्णः परबलापहर्त कबन्धमथनो दिव्यः कम्बुग्रीव शिवप्रियः शङ्खो नीलः सुनिष्पन्नः सुलभः शिशिरात्मकः असंसृष्टोतिथिः शूरः प्रमाथी पापनाशकृत वसुस्रवाः कव्यवाहः प्रतप्तो विश्वभोजनः रामो नीलोत्पलश्यामो ज्ञानस्कन्धो महाद्युतिः पवित्रपादः पापारिर्मणिपूरो नभो गतिः उत्तारणो दुष्कृतिः दुर्धर्षो दुस्सहो भयः अमृतेशो मृतवपुर्धर्मी धर्मः कृपाकरः भर्गो विवस्वानदित्यो योगाचार्यो दिवस्पतिः उदारकीर्तिरुद्योगी वाङ्मयः सदसन्मयः नक्षत्रमालीनाकेशः स्वाधिष्ठानः षडाश्रयः चतुर्वर्गफलो वर्णी शक्तित्रयफलं निधिः विधानगर्भो निर्व्याजो गिरीशो व्यालमर्दनः श्रीवल्लभः शिवारम्भः शान्तिर्भद्रः समञ्जसः भूषयो भूतिकृतभूतिर्भूषणो भूतवाहनः अकायो भक्तकायस्थः कालज्ञानी महावटुः परार्थवृत्तिरचलो विविक्तः श्रुतिसागरः स्वभावभद्रो मध्यस्थः संसारभयनाशनः वेद्यो वैद्यो वियद्गोप्ता सर्वामरमुनीश्वरः सुरेन्द्रः करणं कर्म कर्मकृतकर्म्यधोक्षजः ध्येयो दुर्योधनाधीशः संकल्पः सर्वरीपतिः परमार्थगुरुर्वृद्धः शुचिराश्रितवत्सलः विष्णुर्जिष्णुर्विभुर्वन्द्यो यज्ञोऽस्यो यज्ञपालकः प्रभविष्णुर्ग्रसिष्णुश्च लोकात्मा लोकभावनः केशवः केशियः काव्या कविः कारणकारणं कालकर्ता कालशेषो वासुदेवः पुरुष्टुतः आदिकर्ता वराहश्च माधवो मधुसूदनः नारायणो नरो हंसो विश्वक्सेनो जनार्दनः विश्वकर्ता महायज्ञो ज्योतिष्मान् पुरुषोत्तमः वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः नारसिंहो महाभीमो वक्रदंष्ट्रो नखायुधः आदिदेवो जगत्कर्ता योगीशो गरुडध्वजः गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः पद्मनाभो हृषीकेशो दाता दामोदरः प्रभुः त्रिविक्रमस्त्रिलोकेशो ब्रह्मेशा प्रीतिवर्धनः वामनो दुष्टदमनो गोविन्दो गोपवल्लभः भक्तप्रियोच्युतः सत्यः सत्यकीर्तिर्धृतिः स्मृतिः कारुण्यं करुणो व्यासः पापः शान्तिवर्धनः सन्न्यासी शास्त्रतत्त्वज्ञो मन्दाराद्रिनिकेतनः वदरीनिलयः शान्तः तपस्वी वैद्युतप्रभः भूतावासो गुहावासः श्रीनिवासः स्यापतिः तमोवासो मुदावासः सत्यवासः सनातनः पुरुषः पुष्करः पुण्यः पुष्कराक्षो महेश्वरः
पूर्णमूर्तिः पुराणज्ञः पुण्यदः कीर्तिवर्धनः शङ्खी चक्री गदी सारंगी लांगली मुसली हली किरीटी कुंडली हारी मेखली कवची ध्वजी योद्धा जेता महावीर्यः शत्रुजिच्छत्रुतापनः शास्ता शास्त्रकरः शास्त्रं शङ्करः शङ्करस्तुतः सारथिः सात्विकः स्वामी सामवेद प्रियः समः पवनः संहतः शक्तिः सम्पूर्णाङ्गः समृद्धिमान् स्वर्गदः कामदः श्रीदः कीर्तिदो कीर्तिनाशनः मोक्षदः पुण्डरीकाक्षः क्षीराधिकृतकेतनः सर्वात्मा सर्वलोकेशः प्रेरकः पापनाशनः सर्वव्यापी जगन्नाथः सर्वलोकमहेश्वरः सर्गस्थित्यन्तकृद्देवः सर्वलोकसुखावहः अक्षय्यः शाश्वतोऽनन्तः क्षयवृद्धिविवर्जितः निर्लेपो निर्गुणः सूक्ष्मो निर्विकारो निरञ्जनः सर्वोपाधिविनिर्मुक्तः सत्तामात्रव्यवस्थितः अधिकारी विभुर्नित्यः परमात्मा प्रतापनः अचलो निर्मलो व्यापी नित्यतृप्तो निराश्रयः श्यामो युवा लोहिताक्षो दीप्तास्योमितभाषणः आजानुबाहुः सुमुखः सिंहस्कन्धो महाभुजः सत्यवान् गुणसम्पन्नः स्वयं तेजः सुदीप्तिमान् कालात्मा भगवान् कालः कालचक्रप्रवर्तकः नारायणः परञ्ज्योतिः परमात्मा सनातनः विश्वसं विश्वगोप्ता च विश्वभोक्ता च शाश्वतः विश्वेश्वरो विश्वमूर्तिर्विश्वात्मा विश्वभावनः सर्वभूतसुहृच्छान्तः सर्वभूतानुकम्पनः सर्वेश्वरेश्वरः सर्वः श्रीमानाश्रितवत्सरः सर्वगः सर्वभूतेशः सर्वभूताशयस्थितः अभ्यन्तरस्थस्तमसश्चेता नारायणः परः अनादिनिधनः स्रष्टा प्रजापतिपतिर्हरिः नरसिंहो हृषीकेशः सर्वात्मा सर्वदृग्वशी जगतस्तस्थुकश्चैव प्रभुर्नेता सनातनः कर्ता धाता विधाता च सर्वेषां प्रभुरीश्वरः सहस्रमूर्तिर्विश्वात्मा विष्णुर्विश्वदृगव्ययः पुराणपुरुषः स्रष्टा सहस्राक्षः सहस्रपात् तत्त्वं नारायणो विष्णुर्वासुदेवः सनातनः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परञ्ज्योतिः परं धाम पराकाशः परात्परः अच्युतः पुरुषः कृष्णः शाश्वतः शिव ईश्वरः नित्यः सर्वगतस्थाणु रुग्रः साक्षी प्रजापतिः हिरण्यगर्भः सविता लोककृल्लोकभृद्विभुः रामः श्रीमान् महाविष्णुर्जिष्णुर्देवहितावहः तत्त्वात्मा तारकं ब्रह्म शाश्वतः सर्वसिद्धिदः अकारवाचो भगवान् श्रीर्भूलीलापतिः पुमान् सर्वलोकेश्वरः श्रीमान् सर्वज्ञः सर्वतोमुखः स्वामी सुशीलः सुलभः सर्वज्ञः सर्वशक्तिमान् नित्यः सम्पूर्णकामश्च नैसर्गिकसुहृत्सुखी कृपापीयूषजलधि शरण्यः सर्वदेहिनां श्रीमन्नारायणः स्वामी जगतां पतिरीश्वरः श्रीसहस्रन्यो भूतानां संस्थिताभीष्टदायकः अनन्तः श्रीपतिः रामो गुणभृन्निर्गुणो महान् इति श्री आनंद रामायणे वाल्मीकिये श्रीराम सहस्रनाम स्तोत्रम संपूर्ण। जो साधक
भगवान श्री राम के इस सहस्त्र नाम स्तोत्र का पाठ करता है, भगवान श्री राम की अविचल भक्ति एवं कृपा को प्राप्त करता है। पूरा वीडियो देखने के लिए धन्यवाद। यदि चैनल में नए हैं तो चैनल को सब्सक्राइब अवश्य कर लें, साथ ही बेल आइकन को प्रेस करें एवं कमेंट बॉक्स में अपनी राय अवश्य दें। मिलते हैं अगली वीडियो में, तब तक के लिए जय श्री कृष्ण, जय श्री राधे।